नमस्ते, वेलकम टू भारतीय कला संस्कृति's फोर्थ एनुअल कल्चरल इवेंट। भारतीय कला संस्कृति, अ नॉट फॉर प्रॉफिट ऑर्गेनाइजेशन, वाज फाउंडेड इन 2016 विद द विजन ऑफ प्रमोटिंग इंडियन आर्ट्स एंड कल्चर। एज पार्ट ऑफ दिस विजन, वी कंडक्ट म्यूजिक एंड डांस रिसाइटल्स, संस्कृतम स्टडी ग्रुप्स एंड ऑल्सो स्पॉन्सर स्कॉलरशिप्स टू डिजर्विंग स्टूडेंट्स ऑफ आर्ट्स। भारतीय कला संस्कृति इन कोलैबोरेशन विद सुमानी केतन, अ नॉट फॉर प्रॉफिट स्कूल for the underprivileged, conducts Sumanjali, an annual cultural event to bring more awareness among the underprivileged children about our Indian arts and culture. Swanubhava, an initiation of Sri T.M. Krishnagaru to promote our Indian arts and culture among children, was first conducted in Hyderabad by Bharatiya Kala Samskriti. Bharatiya Kala Samskriti has also conducted several workshops in the past 4 years in Carnatic music, music therapy and dance. Our sincere gratitude to all the volunteers, sponsors and donors, without whose help and support this would not have been possible. We are very happy to have you all join us for our fourth annual cultural event. Thank you. Welcome to this week's episode of Bharatiya Kala Samskriti's fourth annual cultural event. Thank you all for being a part of our celebrations and encouraging us by watching and sharing your comments. In our Samskritam series, hope you are enjoying the various presentations by students of our Samskrita Kalashala. Most of these participants have started their journey of learning Samskritam just a few months ago, and as you can see, are thoroughly enjoying learning the divine language. As part of promoting our Indian culture, Bharatiya Kala Samskriti has been conducting free Samskritam classes for the past 4 years, majorly following the guidelines of Samskrita Bharati, a not-for-profit organization working towards the revival of Samskritam. Tune in every Tuesday to our YouTube channel to watch and enjoy the presentations by students of our Kalashala in this divine language. Thank you. Hari Om. Guru Brahma, Guru Vishnu, गुरुदेवो महेश्वरः, गुरुः साक्षात् परब्रह्म, तस्मै श्रीगुरुवे नमः। अगजानन पद्मार्कं गजाननं महर्निशम्, अनेकदन्तं भक्तानां एकदन्तं उपास्महे। नमो नमः। सर्वेभ्यः शुभोदयः। मम नाम सिंधु मल्लिशेरी, अहम् गृहिणी। गतमासत्रयारभ्य अहम् संस्कृतं भारतीय कला संस्कृत्या कलाशालायां अभ्यासं कुर्वन्ती अस्मि। संस्कृत भाषा मां विस्मायते। संस्कृत भाषा देव भाषा इति सर्वदा मम चिंतनम्। अस्माकं नित्य पूजायां काव्येषु कृतिषु संस्कृतपदानि वयं सर्वदा शृणुमः। एतेषां पदानाम् अर्थं ज्ञातुम् अहं सर्वदा कुतूहली। संस्कृतं पठितुम् अवकाशं प्राप्तुं मम भाग्यम्। अद्य अहम् एकछद्ममुखं गृहे एव कथं करणीयं दर्शयामि। लॉकडाउन काले अहम् एतत् कार्यं कृतवती। भवन्तं दर्शयितुम् इच्छामि। छद्ममुखं कर्तुम् एतानि वस्तूनि
स्वीकरोतु। वे विंशति शतिमान परिमिता चतुरस्साकार वस्त्रे द्वे पञ्चदशा शतिमान परिमिता प्रत्यास्त सूत्रे स्वीकरोतु। प्रथमं एकवस्त्रं स्वीकृत्य मध्ये पुटं कृत्वा समीकरोतु। यथा चलचित्रं दर्शयति तथा पुनः द्विवारं पुटतु समीकरोतु। इदानीं अञ्चयित्वा चिह्नं पश्यतु। चिह्नरेखायाम् अनुपार्श्वे द्वे शतिमानः परिमितपुटं करोतु। तथा एव द्वितीय तृतीय रेखायाम् अनुपार्श्वे अपि करोतु। इदानीं त्रयः पुटाः सन्ति, तेषाम् उपरि समीकरोतु। यस्मिन् भागे पुटाः सन्ति सः भागः दशशतिमानः परिमितं स्थातव्यम्। द्वितीयेन वस्त्रेण तथा एव करणीयम्। तदनन्तरं द्वितीयं वस्त्रं परिवर्तयतु। प्रत्यास्थसूत्रे चलचित्रे कथं दर्शयते तथा स्थापयतु। सूचयां कच्चतु। तदा प्रथमवस्त्रं द्वितीयवस्त्रस्य उपरि स्थापयतु। तदनन्तरं प्रत्यास्थसूत्रे अपि स्थापयित्वा वस्त्रयो मध्ये दशशतिमानः परिमितखिलम् अपि स्थापयित्वा वस्त्रे परितः सीवयतु। इदानीं खिलम् उपयोज्य परिवर्तयतु। खिलम् उपयोज्य तृतीयचिता अपि स्थापितुं शक्नोति। इदानीं छद्ममुखं सिद्धं, पश्यतु छद्ममुखे कर्तुं कियत् सुलभम्। एतत् चलचित्रं पश्यद्भ्यः सर्वेभ्यः धन्यवादः। सर्वेभ्यः नमस्कारः। मम नाम हरिता। अहम् इदानीं शाकानां नामानि संस्कृते वदामि। कदली, हिंडीका, रुञ्जनकम्, केम्बूकम्, रक्तफलम्, मरीचिका,
बेंगलुरु मरीचिका निष्पावः नारिकेलम् पलाण्डुः शुण्टिः आलूकम् धन्यवादः। नमस्ते। गुरुर् ब्रह्मा गुरुर् विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परम ब्रह्मा तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। मम नाम हिमांशु अहम् अद्य सुभाषितं पठामि। अयम् निजः परो वेति गणानां लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। अस्य अर्थः अयम् निजः परो वेति गणानां लघुचेतसाम् अल्पस्वभावं कलवारु इतनु नावारु अतनु परायवाडु अनि लेक्किस्तू उंटारु। उदार चरितानां तु वसुधैव कुटुम्बकम् उदार स्वभावं कलवारु प्रपंचमंतटिनी तन कुटुम्बमे अनि भाविस्तारु। धन्यवादः।